ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ
वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे
विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चि पत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे
विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्। ॐ वाग्देवताय विद्महे विरिञ्चिपत्न्यै च धीमहि तन्नः सरस्वती प्रचोदयात्।